पीताम्बरं करविराजितशङ्खचक्र गौमोदकी सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं यथा आततायिनः शत्रून् येन गुप्तो जयन्मृते। श्रीशुक उवाच वृतः पुरोहितस्त्वष्ट्रः महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाशृणु। श्रीविश्वरूप उवाच दौदाङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासः मन्त्राभ्यां वाक्यदशुषिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोर्वोः उदरे हृत्यतोरसि मुखे शिरस्यानुपूर्व्याद् ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमतापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवाति यकारान्तम् अङ्गुल्यङ्गुष्टपर्वसु न्यसेद्धृतय ओङ्कारं विकारमनुमूर्धने षकारं तु भ्रुवोर्मध्ये नकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जात् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्भुतः सविसर्गं पठन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षा न्यस्ताङ्घ्रिपद्मपदकेन्द्रपृष्ठे दरारि चर्मासि गतेषु चापपाशां ददानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमकेवतु विश्वरूपः दुर्गेष्वडव्याजिमुखादिषु प्रभुः पायात् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपदं च गर्भाः रक्षद्वसो माध्वनि यज्ञकल्पः स्वदंशयोन्नीतधरो वराहः रामो त्रिकूटेष्वत विप्रवासे स लक्ष्मणो व्यात्परदाग्रजोऽस्मान् मामुग्रधर्मात् अखिलात् प्रमादात् नारायणपादुनरच्चहासात् तत्तत्त्वयोगात् अत योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् हयसीषा मां पतिः देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपद्यात् द्वन्द्वात् भयात् ऋषभो निर्जितात्मा
यज्ञश्च लोगादवदाज्जनान्तात् बलोगणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पागण्डगणात् प्रमादात् कल्किकले कालमलात् प्रपातुः धर्मावनायोरुकृतावतारः मां केशवो गतया प्रातरव्याद् गोविन्द आसङ्गवमात्तवेणुः नारायणप्राण उदात्तशक्तिः मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उदात्तरात्रे निशीदये कोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसितरो जनार्दनः दामोदरो व्यात् अनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलदिक्मनेमि ब्रह्मसमन्दात् भगवत्प्रयुक्तं दन्दक्ति सैन्यमाशु कक्षं यथा वातसको युहुदाशः गते स निष्पर्शन विस्फुलिङ्गे निष्पिण्ड्यजिदप्रियासि कूष्माण्डवैनायक यक्षरक्षो बोधग्रहां चूर्णयारीन् त्वं यातु ताणप्रमदप्रेदमात्र पिशाच विभ्रग्रह घोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं दिक्मधारासि वरारि सैन्यम् ईशप्रयुक्तो मम छिन्दि चक्षुंषि चर्मन् शतचन्द्रचादय द्विषामगोणां हर पापसक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केदुभ्यो नृभ्य एव च सरीसृभेभ्यो दंशिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यः न श्रेयप्रतीपकाः येन श्रेयप्रतीपकाः गरुडो भगवान् स्तोत्र तोपच्छन्दमयोपमयप्रभुः रक्षत्वशेषकृच्छ्रेभ्यः विश्वक्सेनक्स्वनामपिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनप्राणान् पाण्डुभार्षदभूषणाः यथा हि भगवानेव वस्तुतः सत्ययत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यतैकात्म्यानुभावानां विकल्परहितस्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पादुः सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षुद्वमतः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातुं वर्मनारायणात्मकं विजेशस्यञ्जसायेन दंशितोऽसुरयूतपान् एतद्धारयमानस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यः व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्कं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिः
वृतो यत्र द्विजक्षयः गगनान्यपदत्सद्यः स विमानो ह्यवाक्षिराः स बालकिल्यवचनाद् अस्तेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतः विश्वरूपा च तक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। न भोग्यवस्तूनि न नाकपृष्टं न सिद्धिलाभं परमेशकाङ्क्षे प्रसन्नमन्तस्मितसुन्दरं ते मुकाम्बुजं दर्शय सन्ततं मे। न भोग्यवस्तूनि न नाकपृष्टं न सिद्धिलाभं परमेशकाङ्क्षे प्रसन्नमन्तस्मितसुन्दरं ते मुकाम्बुजं दर्शय सन्ततं मे। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।